पद्धति एक शौरे शुद्धांतनारीण विहार मणिदर्पण प्रसत्ते संस्थान पदत्राणमुपास्महे शौरे शुद्धांतनारीण विहार मणिदर्पण प्रसत्ते संस्थान पदत्राणमुपास्महे कमलापतिपादुके कदाचित् विहगेन्द्रस्त्वयि बिम्बितो विभाति सविलासगते रंगभर्तुः निजमात्मानमिवोपयातु कामः मणिपंक्तिषु ते दिशामधीशाः प्रतिबिम्बानि निजानि वीक्षमाणाः अभियन्ति मुकुन्द पादुके त्वाम् अधिकारांतर सृष्टिशङ्कैव मणिमौलिशतेन बिम्बितेन प्रणतानां परितसुरासुराणां मुरभिन्मणिपादुके महिम्ना युगपत्तेषु समर्पितेव भासी उपनीतमुपायनं सुरेन्द्रैः प्रतिबिम्बच्छलतस्त्वयि प्रविष्टं स्वयमेव किल प्रसादभुम्ना प्रतिगृह्णासि मुकुन्द पादुके त्वम् रंगेश्वरस्य नवपल्लवलोभनीयौ पादौ कथं नु कठिना स्वयमुद्वहेयम् इत्याकलय्य नियतं मणिपादुके त्वम् पद्मास्तरं वहसि तत्प्रतिबिम्बलक्षात् पादार्पणात् प्रथमतो हरिदश्मरम्ये मध्ये तव प्रतिफलं मणिपादरक्षे मन्ये निदर्शयति रङ्गपतिर्युगान्ते न्यग्रोधपत्रशयितं निजमेव रूपम् यात्रावसानमधिगच्छति रङ्गनाथे विश्राणयस्य अनुपदं मणिपादुके त्वम् प्रायः प्रयाणसमये प्रतिबिम्बितानां तीर्थावगाहमपरं त्रिदशेश्वराणाम् उच्चावचेषु तव रत्नगणेषु मातः वेदाः प्रयाणसमये प्रतिबिम्बिताङ्गः आशङ्कते मधुमिदो मणिपादुके त्वाम् आगामिकल्पकमलासनपङ्क्तिगर्भाम् आलोलरश्मियतां मणिपादुके त्वाम् आरुह्य सञ्चरति रङ्गपतौ सलीलम् अन्तःपुरेषु युगपत्सुदृशो भजन्ते दोलाधिरोहणरसं त्वयि बिम्बिताङ्ग्यः कालेषु राघवपदावनि भक्तिनम्रः कार्याणि देवि भरतो विनिवेदयंस्ते त्वद्रत्नबिम्बिततयापि मुहुस्वकीयां राजासनस्थितिमवेक्ष्य भृशं ललज्जे प्रत्यागते विजयिनि प्रथमे रघूणां विन्यस्यति त्वयि पदं मणिपादरक्षे रत्नौघबिम्बितनिशाचरवानरां त्वां पूर्वक्षणस्थमिव पुष्कलमन्वपश्यन् वैयाकुलीं शमयितुं जगतो वहन्त्या रक्षाधुरां रघुधुरन्धरपादरक्षे प्राज्यं यशः प्रचुरचामरबिम्बलक्ष्यात् प्रायस्त्वया कबलितं प्रतिभूपतीनां प्रतिदिशमुपयाते देवि यात्रोत्सवार्थं त्वयि विहरणकाले बिम्बिते जीवलोके वहसि मणिगणैस्त्वं पादुके रङ्गभर्तुः कबलितसकलार्थां काञ्चिदन्यामवस्थाम् भगवति गरुडस्थे वाहनस्थाः सुरेन्द्राः त्वयि विनिहितपादे भूमिमेवाश्रयन्ति तदपि चरणरक्षे रत्नजाले त्वदीये प्रतिफलितनिजाङ्गास्तुल्यवाहा भवन्ति स्वच्छाकारां सुरयुवतयः स्वप्रतिच्छन्दलक्ष्यात् गाहन्ते त्वां प्रणतिसमये पादुके साभिमानाः स्त्रीरत्नानां परिभवविधौ सृष्टिमात्रेण दक्षां नीचैः कर्तुं नरसकमुनेरुर्वशीमूरुजातां स्वेच्छाकेलिप्रियसहचरीं स्वच्छरत्नाभिरामां
स्थाने स्थाने निहितचरणो निर्विशं रंगनाथः संचारन्ते सह कमलया शेषशय्याधिरूढः त्यक्त्वा वित्वां त्यजति न पुनः स्वप्रतिच्छन्दलक्ष्यात् त्वमेवैकामधिगतवतः केलिसञ्चारकाले पार्श्वे स्थित्वा विनिहितदृशोः पादुकेनन्यलक्ष्यम् त्वद्रत्नेषु प्रतिफलितयोर्नित्यलक्ष्यप्रसादा पद्माभूम्योर्दिशति भवती पादसेवां मुरारेः एकावेकः किल निरविशत्पादुके द्वारकायां क्रीडायोगी कृतबहुतनुः षोडशस्त्रीसहस्रे शुद्धे देवी त्वदुपनिहिते बिम्बितो रत्नजाले भुङ्क्ते नित्यं सकलु भवतीं भूमिकानां सहस्रैः हरिपदनकेषु भवती प्रतिफलति तवैतदपि च रत्नेषु उचितामितः पदावनी बिम्बप्रतिबिम्बतायुवयोः हरिपदनखेषु भवती प्रतिफलति तवैतदपि च रत्नेषु उचितामितः पदावनी बिम्बप्रतिबिम्बतायुवयोः इति बिम्बप्रतिबिम्बपद्धतिः समाप्ता।